ॐ। श्रीमहागणाधिपतये नमः। श्रीगुरुभ्यो नमः। श्रीमात्रे नमः। श्रीमहासरस्वत्यै नमः। ॐ नमः शिवायै च नमः शिवाय। ॐ नमः शिवायै च नमः शिवाय। ॐ नमः शिवायै च नमः శివాయ. శ్రీ శంకర భగవత్పాదులు రచించిన శ్రీ శివానందలహరి స్తోత్రాలు 1 నుంచి 100 శ్లోకాలని నేర్చుకుందాము. ఐంకార హ్రీంకార రహస్యయుక్త శ్రీంకార గూఢార్థ మహావిభూత్యా ఓంకార మర్మ ప్రతిపాదినిభ్యాం నమో నమః శ్రీ గురు పాదుకాభ్యాం. శృతి స్మృతి పురాణానాం ఆలయం కరుణాలయం నమామి భగవత్పాదం శంకరం లోకశంకరం. భూమౌ స్ఖలితపాదానాం భూమిరేవావలంబనం త్వయి జాతాపరాధానాం త్వమేవ శరణం శివే. నమఃశివాయ చ నమఃశివాయ. అథ శ్రీ శంకర భగవత్పాదకృత శివానందలహరీ స్తోత్రం. కళాభ్యాం చూడాలంకృత శశికలాభ్యాం నిజతపః ఫలాభ్యాం భక్తేషు ప్రకటిత ఫలాభ్యాం భవతు మే. శివాభ్యామస్తోకత్రిభువన శివాభ్యాం హృది పునర్భవాభ్యామానందస్ఫురదనుభవాభ్యాం నతిర్యం. గలంతి శంభో త్వచ్చరిత సరితః కిల్బిషరజో దలంతి ధీకుల్యా సరణిషు పతంతి విజయతాం. దిశంతి సంసార భ్రమణ పరితాపోపశమనం వసంతి మచ్చేతో హృద భువి శివానందలహరీ. త్రయీవేద్యం హృద్యం త్రిపురహరమాద్యం త్రినయనం జటాభారోదారం చలదురగహారం మృగధరం మహాదేవం దేవం మయి సదయ భావం పశుపతిం చిదాలంబం సాంబం శివమతి విడంబం హృది భజే. సహస్రం వత్తం తే జగతి విబుధాః క్షుద్రఫలదాః న మన్యే స్వప్నే వా తదనుసరణం తత్కృతఫలం. హరిబ్రహ్మాదీనామపి నికటభాజామసులభం చిరం యాచే శంభో శివ తవ పదాంభోజ భజనం. స్మృతౌ శాస్త్రే వైద్యే శకున కవితా గాన ఫణితౌ పురాణే మంత్రే వా స్తుతి నటన హాస్యేష్వ చతురః. కథం రాజ్ఞాం ప్రీతిర్భవతి మయి కోహం పశుపతే పశుం మాం సర్వజ్ఞ ప్రథిత కృపయా పాలయ విభో. ఘటో వా మృత్పిండోప్యణురపి చ ధూమోऽగ్నిరచలః పటో వా తంతుర్వా పరిహరతి కిం ఘోరశమనం. వృథా కంఠక్షోభం వహసి తరసా తర్కవచసా పదాంభోజం శంభోర్భజ పరమసౌఖ్యం వ్రజసుధీః. మనస్తే పాదాబ్జే నివసతు వచస్తోత్రఫణితౌ करश्चाभ्यर्चायां श्रुतिरपि कथा कर्णनविधौ। तव ध्याने बुद्धिर्नयनयुगलं मूर्तिविभवे। परग्रन्थान् कैर्वा परमशिव जाने परमतः। यथा बुद्धिः शुक्तौ रजतमिति काचाश्मणिमणिः। जले पैष्टे क्षीरं भवति मृगतुष्णासु सलिलम्। तथा देवभ्रान्त्या भजति भवदन्यं जडजनो। महादेवेशं त्वां मनसि च न मत्वा पशुपते। गभीरे कासारे विशति विजने घोरविपिने। विशाले शैले च भ्रमति कुसुमार्धं जडमतिः। समर्प्यैकं चेतः सरसिजमुमानाथ भवते। सुखेनावस्थातुं जन इह न जानाति किमहो। नरत्वं देवत्वं न गमनमृगत्वं मशकता। पशुत्वं कीटत्वं भवतु विहगत्वादिजननम्। सदा त्वत्पादाब्जस्मरणपरमानन्दलहरी। विहारासक्तं चेत् हृदयमिह किं तेन वपुषा। वटुर्वागेही वा यतिरपि जटी वा तदितरो। नरो वा यः कश्चिद् भवतु भव किं तेन भवति। यदीयं हृत्पद्मं यदि भवदधीनं पशुपते। तदीयस्त्वं शम्भो भवसि भवभारं च वहसि। गुहायां गेहे वा बहिरपि वने वाद्रिशिखरे। जले वा वह्नौ वा वसतु वसतेः किं वद फलम्। सदा यस्त्यैवान्तःकरणमपि शम्भो तव पदे। स्थितं चेद्योगोऽसौ स च परमयोगी स च सुखी। असारे संसारे निज भजन दूरे जडधिया। भ्रमन्तं मामन्धं परमकृपया पातुमुचितम्। मदन्यः को दीनस्तव कृपणरक्षाति निपुणः। त्वदन्यः को वा मे त्रिजगति शरण्यः पशुपते। प्रभुस्त्वं दीनानां खलु परमबन्धुः पशुपते। प्रमुख्योऽहं तेषामपि किमुत बन्धुत्वमनयोः। त्वयैव क्षन्तव्याः शिवमदपराधाश्च सकलाः। प्रयत्नात् कर्तव्यं मदवनमियं बन्धुसरणिः। उपेक्षा नो चेत् किं न हरसि भवध्यानविमुखाम्। दुराशा भूयिष्ठां विधिलिपिमशक्तो यदि भवान्। शिरस्तद्वै धात्रं न खलु सुवृत्तं पशुपते। कथं वा निर्यत्नं करनखमुखेनैव लुलितम्। विरिञ्चिद्दीर्घायुर्भवतु भवता तत्परशिरश्चतुष्कं संरक्ष्यं स खलु भुवि दैन्यं लिखितवान्। विचारः को वा मां विशदकृपया पाति शिवते। कटाक्षव्यापारः स्वयमपि च दीनावनपरः। फलाद्वा पुण्यानां मयि करुणया वा त्वयि विभो। प्रसन्नेऽपि स्वामिन् भवदमलपादाब्जयुगलम्। कथं पश्येयं मां स्थगयति नमः सम्भ्रमजुषाम्। निलिम्पानां श्रेणिर्निजकनकमाणिक्यमकुटैः। त्वमेको लोकानां परमफलदो दिव्यपदवीं। वहन्तस्त्वन्मूलां पुनरपि भजन्ते हरिमुखाः। कियद्वा दाक्षिण्यं तव शिवमदाशा च कियती। कदा वा मद्रक्षां वहसि करुणापूरितदृशा। दुराशा भूयिष्ठे दुरधिपगृहद्वारघटके। दुरन्ते संसारे दुरितनिलये दुःखजनके मदायासं किं न व्यपनयसि कस्योपकृतये। वधेयं प्रीतिश्चेत्तव शिवकृतार्थाः खलु वयम्। सदा मोहाटव्यां चरति युवतीनां कुचगिरौ नटत्याशाशाखा स्वटति झटिति स्वैरमभितः। कपालिन् भिक्षो मे हृदयकपिमत्यन्तचपलम् दृढं भक्त्या बद्ध्वा शिव भवदधीनं कुरु विभो। धृतिस्तम्भाधारां दृढगुणनिबद्धां सगमनां विचित्रां पद्माढ्यां प्रतिदिवससन्मार्गघटितां स्मरारे मच्चेतस्फुटपटकुटीं प्राप्य विशदां जय स्वामिन् शक्त्या सह शिवगणैः सेवित विभो। प्रलोभाद्यैरर्धाहरणपरतन्त्रो धनिगृहे प्रवेशोद्युक्तः सन् भ्रमति बहुधा तस्करपते। इमं चेतश्चोरं कथमिह सहे शङ्कर विभो तवाधीनं कृत्वा मयि निरपराधे कुरु कृपाम्। करोमि त्वत्पूजां सपदि सुखदो मे भव विभो विधित्वं विष्णुत्वं दिशसि खलु तस्याः फलमिति। पुनश्च त्वां द्रष्टुं दिवि भुवि वहन् पक्षिमृगताम् अदृष्ट्वा तत्खेदं कथमिह सहे शङ्कर विभो। कदा वा कैलासे कनकमणिसौधे सह गणैः वसन् शम्भोरग्रे स्फुटघटितमूर्ताञ्जलिपुटः। विभो साम्बस्वामिन् परमशिव पाहीति निगदन् विधातॄणां कल्पान् क्षणमिव विनेष्यामि सुखतः। स्तवैर्ब्रह्मादीनां जय जय वचोभिर्नियमिनां गणानां केलीभिर्मदकलमहोक्षस्य ककुदि स्थितं नीलग्रीवं त्रिनयनमुमाश्लिष्टवपुषं कदा त्वां पश्येयं करधृतमृगं खण्डपरशुम्। कदा वा त्वां दृष्ट्वा गिरिश तव भव्याङ्घ्रियुगलं गृहीत्वा हस्ताभ्यां शिरसि नयने वक्षसि वहन् समाश्लिष्याघ्राय स्फुटजलजगन्धान् परिमलानलभ्यां ब्रह्माद्यैर्मुदमनुभविष्यामि हृदये। करस्थे हेमाद्रौ गिरिशनिकटस्थे धनपतौ गृहस्थे स्वर्भूजामरसुरभिचिन्तामणिगणे शिरस्थे शीतांशौ चरणयुगलस्थेऽखिलशुभे कमद्धं दास्येऽहं भवतु भवदर्थं मम मनः। सारूप्यं तव पूजने शिवमहादेवेति सङ्कीर्तने सामीप्यं शिवभक्तिधुर्यजनता साङ्गत्य सम्भाषणे सालोक्यं च चराचरात्मकतनुध्याने भवानीपते सायुज्यं मम सिद्धमत्र भवति स्वामिन् कृतार्थोऽस्म्यहम्। त्वत्पादाम्बुजमर्चयामि परमं त्वां चिन्तयाम्यन्वहं त्वामीशं शरणं व्रजामि वचसा त्वामेव याचे विभो। वीक्षां मे दिश चाक्षुषीं सकरुणां दिव्यैश्चिरं प्रार्थितां शम्भो लोकगुरो मदीयमनसः सौख्योपदेशं कुरु। वस्त्रोद्धूतविधौ सहस्रकरता पुष्पार्चने विष्णुता गन्धे गन्धवहात्मतान्नपचने बर्हिर्मुखाध्यक्षता। पात्रे काञ्चन गर्भतास्ति मयि चेत् बालेन्दुचूडामणे। शुश्रूषां करवाणि ते पशुपते स्वामिन् त्रिलोकी गुरो। नालं वा परमोपकारकमिदं त्वेकं पशूनां पते। पश्यन् कुक्षिगतान् चराचरगणान् बाह्यस्थितान् रक्षितुम्। सर्वामत्यपलायनौषधमतिज्वालाकरं भीकरम्। निक्षिप्तं गरलं गलेन गिलितं नोद्गीर्णमेव त्वया। ज्वालोग्रः सकलामरातिभयदः क्ष्वेलः कथं वा त्वया। दृष्टः किं च करे धृतः करतले किं पक्वजम्बूफलम्। जिह्वायां निहितश्च सिद्धघुटिका वा कण्ठदेशे भृतः। किं ते नीलमणिर्विभूषणमयं शम्भो महात्मन् वद। नालं वा सकृदेव देव भवतः सेवा नतिर्वानुतिः। पूजा वा स्मरणं कथा श्रवणमप्यालोकनं मादृशाम्। स्वामिन्न स्थिरदेवतानुसरणायासेन किं लभ्यते। का वा मुक्तिरितः कुतो भवति चेत् किं प्रार्थनीयं तदा। किं ब्रूमस्तव साहसं पशुपते कस्यास्ति शम्भो भवद्धैर्यं चेदृशमात्मनः स्थितिरियं चान्यैः कथं लभ्यते। भ्रश्यद्देवगणं त्रसन्मुनिगणं नश्यत्प्रपञ्चं लयम्। पश्यन्निर्भय एक एव विहरत्यानन्दसान्द्रो भवान्। योगक्षेमधुरन्धरस्य सकलश्रेयः प्रदोद्योगिनो। दृष्टादृष्टमतोपदेशकृतिनो बाह्यान्तरव्यापिनः। सर्वज्ञस्य दयाकरस्य भवतः किं वेदितव्यं मया। शम्भो त्वं परमान्तरङ्ग इति मे चित्ते स्मराम्यन्वहम्। भक्तो भक्तिगुणावृते मुदमृता पूर्णे प्रसन्ने मनः कुम्भे साम्ब तवाङ्घ्रिपल्लवयुगं संस्थाप्य संवित्फलम्। सत्त्वं मन्त्रमुदीरयन्निजशरीरागारशुद्धिं वहन्। पुण्याहं प्रकटीकरोमि रुचिरं कल्याणमापादयन्। आम्नायां बुद्धिमादरेण सुमनः सङ्घाः समुद्यन्मनोमन्थानम्। दृढभक्तिरज्जसहितं कृत्वा मथित्वा ततः। सोमं कल्पतरुं सुपर्वसुरभिं चिन्तामणिं धीमताम्। नित्यानन्दसुधां निरन्तररमा सौभाग्यमातन्वते। प्राक्पुण्याचलमार्गदर्शितसुधामूर्तिः प्रसन्नः शिवः। सोमः सद्गणसेवितो मृगधरः पूर्णस्तमो मोचकः। चेतः पुष्करलक्षितो भवति चेदानन्दपाथो निधिः। प्रागल्भ्येन विजृम्भते सुमनसां वृत्तिस्तदा जायते। धर्मो मे चतुरङ्घ्रिकः सुचरितः पापं विनाशं गतम्। कामक्रोधमदादयो विगलिताः कालाशुखाविष्कृताः। ज्ञानानन्दमहौषधिः सुफलिता कैवल्यनाथे सदा। मान्ये मानसपुण्डरीकनगरे राजावतंसे स्थिते। धीयन्त्रेण वचो घटेन कविता कुल्योपकुल्याक्रमैः। आनीतैश्च सदाशिवस्य चरिताम्भोराशि दिव्यामृतैः। हृत्केदारयुताश्च भक्तिकलमाः साफल्यमातन्वते। दुर्भिक्षा मम सेवकस्य भगवन् विश्वेश भीतिः कुतः। पापोत्पात विमोचनाय रुचिरैश्वर्याय मृत्युञ्जय स्तोत्रध्याननति प्रदक्षिण सपर्यालोकनाकर्णने जिह्वा चित्तशिरोऽङ्घ्रिहस्तनयन श्रोत्रैरहं प्रार्थितो मामाज्ञापय तन्निरूपय मुहुर्मामेव मामेव च। गाम्भीर्यं परिखापदं घनधृतिः प्राकार उद्यद्गुणस्तोमश्चाप्तबलं घनेन्द्रियचमोद्वाराणि देहे स्थितः। विद्यावस्तु समृद्धिरित्यखिल सामग्री समेते सदा दुर्गातिप्रियदेव मामकमनो दुर्गे निवासं कुरु। मा गच्छत्वमितस्ततो गिरिश भो मय्येव वासं कुरु। स्वामिन्नादिकिरात मामकमनः कान्तारसीमान्तरे वर्तन्ते बहुशो मृगा मदजुषो मात्सर्यमोहादयः। तान् हृत्वा मृगया विनोदरुचिता लाभं च सम्प्राप्स्यसि। करलग्नमृगः करीन्द्रभङ्गो घनशार्दूलविखण्डनोऽस्तजन्तुः गिरिशो विशदाकृतिश्च चेतः कुहरे पञ्चमुखोऽस्ति मे कुतो भीः। छन्दःशाखिशिखान्वितैर्द्विजवरैः संसेविते शाश्वते सौख्यापादिनिखेदभेदिनि सुधासारैः फलैर्दीपिते। चेतः पक्षिशिखामणे त्यज वृथा संचारमन्यैरलम् नित्यं शङ्करपादपद्मयुगली नीडे विहारं कुरु। आकीर्णेन खराजिकान्तिविभवैरुद्यत्सुधावैभवैः आधौ तेऽपि च पद्मरागललिते हंसव्रजैराश्रिते। नित्यं भक्तिवधूगणैश्च रहसि स्वेच्छाविहारं कुरु। स्थित्वा मानसराजहंसगिरिजानाथाङ्घ्रिसौधान्तरे शम्भुध्यानवसन्तसङ्गिनि हृदा रामेघजीर्णच्छदाः स्रस्ता भक्तिलताच्चटा विलसिताः पुण्यप्रवालश्रिताः। दीप्यन्ते गुणकोरकाजपवचः पुष्पाणि सद्वासना ज्ञानानन्दसुधामरन्दलहरी संवित्फलाभ्युन्नतिः। नित्यानन्दरसालयं सुरमुनिस्वान्ताम्बुजाताश्रयम् स्वच्छं सद्विजसेवितं कलुषहृत्सद्वासनाविष्कृतम् शम्भुध्यानसरोवरं व्रजमनोहं सावतं सस्थिरम्। किं क्षुद्राश्रयपल्वलभ्रमणसञ्जातश्रमं प्राप्स्यसि। आनन्दामृतपूरिता हरपदाम्भोजालवालोद्यता स्थैर्योपघ्नमुपेत्य भक्तिलतिका शाखोपशाखान्विता। उच्छैर्मानसकायमानपटलीमाक्रम्य निष्कल्मषा नित्याभीष्टफलप्रदा भवतु मे सत्कर्म संवर्धिता। सन्ध्यारम्भविजृम्भितं श्रुतिशिरस्थानान्तराधिष्ठितम् सप्रेम भ्रमराभिराममसकृत्सद्वासनाशोभितम् भोगीन्द्राभरणं समस्तसुमनः पूज्यं गुणाविष्कृतम् सेवे श्रीगिरिमल्लिकार्जुनमहालिङ्गं शिवालिङ्गितम्। भृङ्गीच्छानटनोत्कटः करिमदग्राही स्फुरन्माधवाह्लादो नादयुतो महासितवपुः पञ्चेषुणा चादृतः। सत्पक्षः सुमनो वनेषु स पुनः साक्षान्मदीये मनोराजीवे भ्रमराधिपो विहरतां श्रीशैलवासी विभुः। कारुण्यामृतवर्षिणं घनविपद्ग्रीष्मच्छिदा कर्मठम् विद्यासस्य फलोदयाय सुमनः संसेव्यमिच्छाकृतिम् नृत्यद्भक्तमयूरमद्रिनिलयं चञ्चज्जटामण्डलम् शम्भो वाञ्छति नीलकन्धर सदा त्वां मे मनश्चातकः। आकाशेन शिखी समस्तफणिनां नेत्राकलापीनतानुग्राही प्रणवोपदेशनिनदैः केकीति योगीयते। श्यामां शैलसमुद्भवां घनरुचिं दृष्ट्वा नटन्तं मुदा वेदान्तोपवने विहाररसिकं तं नीलकण्ठं भजे। सन्ध्याघर्मदिनात्ययो हरिकराघातप्रभूतानकद्वानो वारिदगर्जितं दिविशदां दृष्टिच्छटा चञ्चला भक्तानां परितोषबाष्पविततिर्वृष्टिर्मयूरी शिवा। यस्मिन्नुज्ज्वलताण्डवं विजयते तं नीलकण्ठं भजे। आध्यायामित तेजसे श्रुतिपदैर्वेद्याय साध्यायते विद्यानन्दमयात्मने त्रिजगतः संरक्षणोद्योगिने ध्येयायाखिलयोगिभिः सुरगणैर्गेयाय मायाविने सम्यक्ताण्डवसम्भ्रमाय जटिने सेयं नतिः शम्भवे। नित्याय त्रिगुणात्मने पुरजिते कात्यायनी श्रेयसे सत्यायादिकुटुम्बिने मुनिमनः प्रत्यक्षचिन्मूर्तये मायासृष्टजगत्त्रयाय सकलाम्नायान्तसञ्चारिणे सायन्ताण्डवसम्भ्रमाय जटिने सेयं नतिः शम्भवे। नित्यं स्वादरपूरणाय सकलानुद्दिश्य वित्ताशया व्यर्थं पर्यटनं करोमि भवतः सेवां न जाने विभो। मज्जन्मान्तरपुण्यपाकबलतस्त्वं शर्व सर्वान्तरः तिष्ठस्येव हि तेन वा पशुपते ते रक्षणीयोऽस्म्यहम्। एको वारिजबान्धवः क्षितिनभो व्याप्तं तमोमण्डलम् भित्त्वा लोचनगोचरोऽपि भवति त्वं कोटिसूर्यप्रभः। वेद्यः किं न भवस्य हो घनतरं कीदृग्भवेन्मत्तमः। तत्सर्वं व्यपनीय मे पशुपते साक्षात् प्रसन्नो भव। हंसः पद्मवनं समिच्छति यथा नीलाम्बुदं चातकः कोकः कोकनदप्रियं प्रतिदिनं चन्द्रं चकोरस्तथा। चेतो वाञ्छति मामकं पशुपते चिन्मार्गमृग्यं विभो। गौरीनाथ भवत्पदाब्जयुगलं कैवल्यसौख्यप्रदम् रोधस्तोयहृतश्रमेण पथिकश्चायां तरोर्वृष्टितो भीतस्वस्थगृहं गृहस्थमतिथिर्दीनः प्रभुं धार्मिकम् दीपं सन्तमसाकुलश्च शिखिनं शीतावृतस्त्वं तथा चेतः सर्वभयापहं व्रजसुखं शम्भोः पदाम्भोरुहम्। अङ्कोलं निजबीजसन्ततिरयस्कान्तोपलं सूचिका साध्वी नैज विभुं लताक्षितिरुहं सिन्धुः सरिद्वल्लभम् प्राप्नोतीह यथा तथा पशुपतेः पादारविन्दद्वयम् चेतो वृत्तिरुपेत्य तिष्ठति सदा सा भक्तिरित्युच्यते। आनन्दाश्रुभिरातनोति पुलकं नैर्मल्यतश्चादनम्। वाचा शङ्खमुखे स्थितैश्च जठरापूर्तिं चरित्रामृतैः। रुद्राक्षैर्भसितेन देववपुषो रक्षां भवद्भावनापर्यङ्के विनिवेश्य भक्तिजननी भक्तार्भकं रक्षति। मार्गावर्तितपादुका पशुपते रङ्गस्य कूर्चायते। गण्डूषाम्बुनिषेचनं पुररिपोर्दिव्याभिषेकायते। किञ्चिद्भक्षितमांसशेषकबलं नव्योपहारायते। भक्तिः किं न करोत्यहो वनचरो भक्तावतंसायते। वक्षस्ताडनमन्तकस्य कठिनापस्मारसम्मर्दनम् भूभृत्पर्यटनं नमत्सुरशिरः कोटीरसङ्घर्षणम्। कर्मेन्दं मृदुलस्य तावकपदद्वन्द्वस्य गौरीपते। मच्चेतो मणिपादुका विहरणं शम्भो सदाङ्गीकुरु। वक्षस्ताडनशङ्कया विचलितो वैवस्वतो निर्जराः। कोटीरोज्ज्वलरत्नदीपकलिका नीराजनं कुर्वते। दृष्ट्वा मुक्तिवधूस्तनोति निभृताश्लेषं भवानीपते। यच्चेतस्तव पादपद्मभजनं तस्येह किं दुर्लभम्। क्रीडार्थं सृजसि प्रपञ्चमखिलं क्रीडामृगास्ते जनाः। यत्कर्माचरितं मया च भवतः प्रीत्यै भवत्येव तत्। शम्भो स्वस्य कुतूहलस्य करणं मच्चेष्टितं निश्चितम्। तस्मान्मामकरक्षणं पशुपते कर्तव्यमेव त्वया। बहुविधपरितोषबाष्पूरस्फुटपुलकाङ्कितचारुभोगभूमिं चिरपदफलकाङ्क्षि सेव्यमानां परमसदाशिवभावनां प्रपद्ये। अमितमुदमृतं मुहुर्दुहन्तीं विमलभवत्पदगोष्ठमावसन्तीं सदय पशुपते सुपुण्यपाकां मम परिपालय भक्तिदेनुमेकाम्। जडता पशुता कलङ्किता कुटिलचरत्वं च नास्ति मयि देवा। अस्ति यदि राजमौले भवदाभरणस्य नास्मि किं पात्रम्। अर्हसि रहसि स्वतन्त्रबुद्ध्या परिवसितुं सुलभः प्रसन्नमूर्तिः। अगणितफलदायकः प्रभुर्मे जगदधिको हृदि राजशेखरोऽस्ति। आरूढभक्तिगुणकुञ्चितभावचापयुक्तैः शिवस्मरणबाणगणैरमोघैः निर्जित्य किल्बिषरिपून्विजयी सुधीन्द्रः सानन्दमावहति सुस्थिरराजलक्ष्मीम्। ध्यानाञ्जनेय समवेक्ष्य तमः प्रदेशम् भित्त्वा महाबलिभिरीश्वरनाममन्त्रैः दिव्याश्रितं भुजगभूषणमुद्वहन्ति ये पादपद्ममिह ते शिवते कृतार्थाः। भूदारतामुदवहद्यदपेक्षया श्रीभूदार एव किमतः सुमते लभस्व। केदारमाकलितमुक्तिमहौषधीनां पादारविन्दभजनं परमेश्वरस्य। आशापाशक्लेशदुर्वासनादिखेदोद्युक्तैर्दिव्यगन्धैरमन्दैः आशाशाटीकस्य पादारविन्दं चेतः पेटीं वासितां मे तनोतु। कल्याणिनं सरसचित्रगतिं सवेगं सर्वेङ्गितज्ञमनघं ध्रुवलक्षणाढ्यं चेतस्तु रङ्गमधिरुह्य चरस्मरारे नेतः समस्तजगतां वृषभादिरूढ। भक्तिर्महेशपदपुष्करमावसन्ती कादम्बिनीव कुरुते परितोषवर्षम्। सम्पूरितो भवति यस्य मनस्तटाकस्तज्जन्म सस्यमखिलं सफलं च नान्यत्। बुद्धिस्थिरा भवतुमीश्वरपादपद्मसक्ता वधूर्विरहिणीव सदा स्मरन्ती। सद्भावनास्मरणदर्शनकीर्तनादि सम्मोहितेन शिवमन्त्रजपेन विन्ते। सदुपचारविधिष्वनुबोधितां सविनयां सुहृदं समुपाश्रिताम्। मम समुद्धर बुद्धिमिमां प्रभो वरगुणेन नवोढवधूमिव। नित्यं योगि मनः सरोजदलसञ्चारक्षमस्त्वत्क्रमः शम्भो तेन कथं कठोरयमराड्वक्षः कवाटक्षतिः। अत्यन्तं मृदुलं त्वदङ्घ्रियुगलं हामे मनश्चिन्तयते तल्लोचनगोचरं कुरु विभो हस्तेन संवाह मे। एष्यत्येष जनिं मनोऽस्य कठिनं तस्मिन्नटानीतिमद्रक्षायै गिरिसीम्नि कोमलपदन्यासः पुराभ्यासितः। नो चेद्दिव्यगृहान्तरेषु सुमनस्तल्पेषु वेद्यादिषु प्रायः सत्सु शिलातलेषु नटनं शम्भो किमर्थं तव। कञ्चित्कालमुमामहेश भवतः पादारविन्दार्चनैः कञ्चिद्ध्यानसमाधिभिश्च नतिभिः कञ्चित् कथाकर्णनैः कञ्चित् कञ्चिदवेक्षणैश्च नुतिभिः कञ्चिद्दशामीदृशीम्। यः प्राप्नोति मुदा त्वदर्पितमना जीवन् समुक्तः खलु। बाणत्वं वृषभत्वमद्धवपुषा भार्या त्वमार्यापते घोणित्वं सखिता मृदङ्गवहता चेत्यादिरूपं दधौ। त्वत्पादे नयनार्पणं च कृतवान् त्वद्देहभागो हरिः पुण्यात् पुण्यतरः स एव हि न चेत् को वा तदन्योऽधिकः। जननमृतियुतानां सेवया देवतानां न भवति सुखलेशः संशयो नास्ति तत्र। अजनिममृतरूपं साम्बमीशं भजन्ते य इह परमसौख्यं ते हि धन्या लभन्ते। शिव तव परिचर्या सन्निधानाय गौर्या भव मम गुणधुर्यां बुद्धिकन्यां प्रदास्ये। सकलभुवनबन्धो सच्चिदानन्दसिन्धो सदय हृदय गेहे सर्वदा संवसत्वम्। जलधिमथनदक्षो नैव पातालखेदी न च वनमृगयायां नैव लुब्धः प्रवीणः। अशनकुसुमभूषा वस्त्रमुख्यां सपर्यां कथय कथमहन्ते कल्पयानीन्दुमौले। पूजाद्रव्यसमृद्धयो विरचिताः पूजां कथं कुर्महे पक्षित्वं न च वाक्किटित्वमपि न प्राप्तं मया दुर्लभम्। जाने मस्तकमङ्घ्रिपल्लवमुमा जाने न तेऽहं विभो न ज्ञातं हि पितामहेन हरिणा तत्त्वेन तद्रूपिणा। अशनं गरलं फणीकलापो वसनं चर्म च वाहनं महोक्षः। मम दास्यसि किं किमस्ति शम्भो तव पादाम्बुजभक्तिमेव देहि। यदा कृताम्भोनिधिसेतुबन्धनः करस्थलाधः कृतपर्वताधिपः भवानि ते लङ्घितपद्मसम्भवस्तथा शिवार्चास्तव भावनाक्षमः। नतिभिर्नुतिभिस्त्वमीश पूजाविधिभिर्ध्यानसमाधिभिर्न तुष्टः। धनुषा मुसलेन चाश्मभिर्वा वदते प्रीतिकरं तथा करोमि। वचसा चरितं वदामि शम्भोरहमुद्योगविधासु ते प्रसक्तः। मनसा कृतिमीश्वरस्य सेवे शिरसा चैव सदाशिवं नमामि। आद्या विद्या हृद्गता निर्गतासीत् विद्या हृद्या हृद्गता त्वत्प्रसादात्। सेवे नित्यं श्रीकरं त्वत्पदाब्जं भावे मुक्तेर्भाजनं राजमौले। दूरीकृतानि दुरितानि दुरक्षराणि दौर्भाग्यदुःखः दुरहं कृति दुर्वचांसि। सारं त्वदीयचरितं नितरां पिबन्तं गौरी समामिह समुद्धर सत्कटाक्षैः। सोमकलाधरमौले कोमलघनकन्धरे महामहसि स्वामिनि गिरिजानाथे मामकहृदयं निरन्तरं रमताम्। सारसनाते नयने तावेव करौ स एव कृतकृत्यः। या ये यौ यो भर्गं वदति क्षेते सदार्चनः स्मरति। अतिमृदुलौ मम चरणावति कठिनं ते मनो भवानीशा। इति विचिकित्स्यां सन्त्यजः शिव कथमासीत् गिरौ तथा प्रवेशः। धैर्याङ्कुशेन निभृतं रभसादाकृष्य भक्तिशृङ्खलया। पुरहरचरणालाने हृदयमदेभं बधानचिद्यन्त्रैः। प्रचरत्यभितः प्रगल्भवृत्त्या मदवानेश मनः करीगरीयान्। परिगृह्य नयेन भक्तिरज्वा परमस्ताणुपदं दृढं नयामुम्। सर्वालङ्कारयुक्तां सरलपदयुतां साधुवृत्तां सुवर्णां सद्भिः संस्तूयमानां सरसगुणयुतां लक्षितां लक्षणाढ्याम् उद्यद्भूषाविशेषामुपगतविनयां द्योतमानार्धरेखाम्। कल्याणीं देवगौरी प्रिय मम कविता कन्यकां त्वं गृहाण। इदन्ते युक्तं वा परमशिवकारुण्यजलधे गतौ तिर्यग्रूपं तव पदशिरोदर्शनधिया। हरिब्रह्माणौ तौ दिवि भुवि चरन्तौ श्रमयुतौ कथं शम्भो स्वामिन् कथय मम वेद्योऽसि पुरतः। स्तोत्रेणालमहं प्रवच्मि न मृषा देवा विरिञ्चादयः। स्तुत्यानां गणना प्रसङ्गसमये त्वामग्रगण्यं विदुः। माहात्म्याग्रविचारणप्रकरणे धानातुषस्तोमवद्धूतास्त्वां विदुरुत्तमोत्तमफलं शम्भो भवत्सेवकाः। इति श्रीशङ्करभगवत्पादकृत शिवानन्दलहरी स्तोत्रं सम्पूर्णम्। क्षमा प्रार्थना। यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वर। विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व परमेश्वर। सर्वं श्री उमामहेश्वरार्पणमस्तु। नमः శివాయై చ నమః శివాయ. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. కామెంట్ బాక్స్లో మీ కామెంట్స్ని తెలియజేయండి. అందరికీ ధన్యవాదములు. ఓం నమః శివాయ.